ॐ श्रौत्रार्हन्ति च निर्मुन्यैर्महर्षिभिरहर्दिवन्तो स्तूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 15 पाठः गतपाठः प्रवृत्तः। अस्मिन् 15 पाठे सर्वादौ सत्सु द्विषदृहदुह इत्यादि सूत्रस्य अवशिष्टानि यानि उदाहरणानि तानि सर्वाण्यपि क्रमशः अस्माभिः दृष्टानि। तत्र विगतपाठे एव इदं सूत्रम् अस्माभिः आरब्धमासीत्। गतपाठे तु गोधुक् प्रधुक् अश्वयुक् प्रयुक् वेदवित् विनिवद् इत्यादीनि रूपाणि सर्वाण्यपि दृष्टानि। ततः अग्रग्रामाभ्यां नयतेरणो वाच्यः इति वार्तिकं पठितम्। अग्रणीः ग्रामणीः इति रूपद्वयं साधितम्। ततः भजोण्विः इति सूत्रं पठितं। सुप्युपसर्गे चोपपदे भजेर्णिः स्यात् इति सूत्रस्य अर्थः दृष्टः। अंशभाक् प्रभाक् इति उदाहरणद्वयं साधितं। तदनन्तरम् अदोनन्ये इति सूत्रं पठितम्। अदधातोः अनन्ये उपपदे विट् स्यात्। आममत्ति आमात् सस्यात् कणाद् इत्यादीनि अपि अत्र अवगन्तव्यानि। कणाद् महर्षिः आसीत् खलु। अस्तु, प्रत्युदाहरणं तु अन्नादः इति पठितं। ततः क्रव्ये च इति सूत्रं पठितम्। अदेर्विट् इति तत्र उक्तम्। पूर्वेण सिद्धे वचनम् अणबाधनार्थं भवति इति च उक्तम्। क्रव्यात् इति रूपम् अत्र साधितम्, अर्थात् आममांसभक्षकः। ततः उक्तं कथं तर्हि क्रव्यादोस्रप आशर इति पक्वमांसशब्दे उपपदे नाम पक्वमांस इति उपपदे सति अणप्रत्ययः भवति। तस्य च क्रव्यादेशः पृषोदरादित्वात् भवति। पृषोदरादीनि यथोपदिष्टम् इत्यनेन भवति। अतः कणादः कणाद् इति रूपद्वयम् अर्थभेदेन अस्माभिः अत्र ज्ञातम्। ततः दुहः कब्घश्च इति अग्रिमं सूत्रम् अत्र पठितम्। सुप्युपपदे दुहधातोः कप्रत्ययः प्रकृतेः घान्तादेशश्च भवति। कामदुघः इति रूपम् अत्र साधितम्। ततः अन्येभ्यो दृश्यन्ते इति सूत्रं पठितं। छन्दसि इति तु अत्र न सम्बध्यते। मनिन् क्वनिप् वनिप् विच् एते प्रत्ययाः धातोः भवन्ति इत्युक्तम्। अत्रैव नेड्वशीकृति इति इणनिषेधविधायकं सूत्रं पठितं। सुशर्मा प्रतिरित्वा इति मनिनः क्वनिपः च उदाहरणं दृष्टम्। ततः विजायते इति विजावा इति वनिबन्तस्य उदाहरणे बिड्वनोरुनासिकः स्यात् इत्यनेन आत्वविशेषः दृष्टः। ओण्डृधातोः वनिबन्तः अवावा इत्यपि प्रयोगः दृष्टः। विजन्तस्तु रोट् रेट् इति रूपद्वयं दृष्टं। सुगण इति च अन्येभ्यो दृश्यन्ते इत्यनेन अत्र इमानि उदाहरणानि सर्वाणि साधितानि। ततः क्विप् च इति अग्रिमं सूत्रम् अस्माभिः अत्र पठितम्। अयमपि दृश्यते। सत्सु द्विष इति तु अस्य एव प्रपञ्चः भवति इत्युक्तम्। उखास्रत् पर्णध्वत् वाहभ्रट् इत्यादीनि उदाहरणानि क्रमशः अत्र अस्माभिः साधितानि। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। क्विप् च अयमपि इति सर्वधातुभ्यः सोपपदेभ्यः निरुपपदेभ्यश्च छन्दसि लोके च क्विप् दृश्यते इत्यर्थः। ततः उक्तं
नन्वनेनैव सिद्धे सत्सूदुषेति सूत्रे सूत्रम् इति भवेत् वस्तुतः व्याख्याने। व्यर्थम् इत्यतः आह सत्सूदुषेति सत्सूद्विष इति सूत्रं तु क्विप्च इत्यस्यैव प्रपञ्च इत्यर्थः। उखासरदिति उखायाः स्रंसते इति विग्रहः। स्रंसेः क्विप् अनिदिताम् इति न लोपः वंसु स्रंसु इति दत्त्वम् एवं पर्णद्धत् पर्णाध्वंसत इति विग्रहः। वाहभ्रडिति वाहाद्भ्रश्यति इति विग्रहः वाहाद्भ्रश्यति इति विग्रहः। व्रश्चादिना शः इति एतावत्पर्यन्तः व्याख्याभागः च अस्माभिः अत्र पठितः। अयं पञ्चदशः पाठः पूर्वकृदन्तप्रकरणस्य अस्माकं क्रमे प्रवृत्तः अभूत्। अधुना तावत् प्रकरणस्यास्य तत्र अग्रिमः षोडशः पाठः पूर्वकृदन्तप्रकरणस्य षोडशः पाठः अस्मत्क्रमे अत्र आरब्धः भवति। तत्र अग्रिमं सूत्रं पठनीयम् अस्ति। मूले व्याख्यायाञ्च सूत्रं दृश्यते अन्तः इति। एवं खलु सूत्रे एकमेव पदं भवति, प्रथमा विभक्तिः अत्र भवति। व्याख्याता कथयति अनितेः इति सूत्रम् अनुवर्तते। तत्र अस्य सूत्रस्य अनुवृत्तिविषये ज्ञातव्यं चेत् तर्हि अष्टमाध्यायः द्रष्टव्यः। बहुत्र इदं सूत्रं पठितं वर्तते। षष्ठाध्यायस्य द्वितीयपादस्य स्थलत्रये अस्ति। षष्ठाध्यायस्य द्वितीयपादस्य 92तमं सूत्रं, 43-शततमं सूत्रं, 970-शततमं च सूत्रम् इदं भवति। अष्टमाध्याये तु इदं चतुर्थपादस्य 20 इदं सूत्रं भवति। तत्र इतः प्राक्तनं सूत्रमेव अनितेः तावदेव भवति, तद् अनुवर्तते इति कथयति। अग्रे कथयति रसाभ्यां नोणः इति च नाम णत्वप्रकरणस्थमिदं सूत्रं भवति इति भावः। अन्त इति षष्ठ्यर्थे प्रथमा अस्ति, परन्तु षष्ठ्यर्थे वर्तते। सा च व्यत्ययेन भवति। व्यत्ययेन एषा प्रथमा षष्ठ्यर्थे अस्ति इति। पदस्यान्तो विवक्षितः उपसर्गादसमासेऽपि उपसर्गादित्यनुवर्तते। तदाह पदान्तस्येत्यादिना मूले सूत्रार्थः द्रष्टव्यः। पदान्तस्य अनितेः नस्य णत्वं स्यात् उपसर्गस्थाननिमित्तात् परश्चेत्। हे प्राण एवं खलु कथयति व्याख्यातः हे प्राण इति। प्रपूर्वात् इनेः प्रपूर्वात् अनेः अनप्राणनिति धातुः अस्ति खलु। क्विबन्तात् क्विप्केन क्विप् च इत्यनेन सम्बोधनैकवचनस्य हल्ङ्यादिलोपः। एवं खलु नस्य णः हे प्राण कथयति न लोपस्तु न कुतः नङीसम्बुद्ध्योः इति निषेधात्। सः च निषेधः पूर्वं पठितः अस्ति अस्माभिः। एवं खलु हे प्राण इति रूपम् अत्र सिद्धं भवति। प्राणप्राणौ प्राणाः। एवम् अन्यानि अपि रूपाणि अत्र द्रष्टव्यानि। सम्बोधने इदम् उच्यमानं वर्तते। पदान्तस्य इति पदान्तेणत्वं न भवति इत्युच्यते खलु। तस्यापि प्रतिप्रसवः अयं। नाम पदान्ते अत्र अन्धातोः नकारः अस्ति, तस्य णत्वं भवत्येव। उपसर्गस्थान्निमित्तात् परः यदि सः अन्धातोः नकारः पदान्तस्य अनितेः नस्य णत्वं स्यात् उपसर्गस्थान्निमित्तात् इति पठितम्। समीचीनम्। इति अन्तः इति एतत् सूत्रगतः विशेषः भवति। अतः सर्वत्र पदान्तेणत्वं न भवति इत्यपि नास्ति।
तस्यापि प्रसवाः कतिपये वर्तन्ते तेषु अयम् अपवादो वा अथवा विशेषविधानं वा समीचीनम् अग्रे मित्रशीरिति मूले किमुच्यमानमस्ति पश्यन्तु शास इदं हलोः सूत्रं पठितं खलु इति त्वं क्व मित्राणि शास्ति इति मित्रशीः इति अस्ति लक्ष्यं सम्यक् तर्हि मित्र इति उपपदे शासु अनुशिष्टौ इति धातोः क्विप् केन क्विप् च इत्यनेन मित्र शास् क्विपः सर्वलोपः शास् इदं हलोः इत्यनेन सूत्रेण शासः आकारस्य स्थाने इकारः मित्रशिस् मित्रशिस् एवं ततः शासिवसिकसीनाञ्च इत्यनेन सकारस्य रुत्वं भवति तद् व्याख्याता कथयन्नस्ति प्रक्रियां मित्राणि शास्ति इति विग्रहः शासेः क्विप् शास् इदं हलोः इति उपधायाः इत्त्वम् एवं खलु आम् रोरुपधायाः दीर्घ इकः एवं खलु अत्र शासिवसिकसीनाञ्च इत्यनेन सत्यं षत्वमपि भवेत् षत्वानन्तरं ससजुषोरुः सु इत्येतस्य तु हल्ङ्यानेन लोपः भवति परन्तु शासिवसिकसीनाञ्च इत्यनेन यत् षत्वं विधीयते तस्य ससजुषोरुः इत्यस्य दृष्टौ असिद्धत्वात् सान्तत्वमेव लभ्यते अतः ससजुषोरुः इत्यनेन रुत्वं भवति रोर्वधाय दीर्घिकः इति तु व्याख्यात्र उक्तमेव अतः तत्र मित्रशीर् इति जायते रेफस्य विसर्गे सति मित्रशीः इति रूपं सिद्धं भवति मित्राणि यः शास्ति सः मित्रशीः इति भवति मित्रशिर् इति प्रातिपदिकम् अस्माभिः दृष्टं मित्रशीः मित्रशिरौ मित्रशिरः मित्रशीः मित्रशिशौ मित्रशिशः इत्येवम् अत्र रूपाणि द्रष्टव्यानि व्याख्याता वदति मित्रशिशौ इत्यादौ अपदान्तत्वान्न दीर्घः प्रथमाविभक्तेः द्विवचने बहुवचने वा तत्र अपदान्तत्वं भवति इति कृत्वा दीर्घः तत्र न भवति इति भावः समीचीनं ततः अग्रे उच्यते अग्रे वार्तिकमस्ति व्याख्याता इङ्गितं करोति आशासः क्वा विधिः मूले पश्यन्तु आशासः क्वौ उपधाया इत्त्वं वाच्यं कथयति आङ्ः शासु इच्छायामिति आत्मनेपदी तस्य शासिदं हलोः इति इत्त्वं तु न भवति अत्र परस्मैपदिन एव शासेरग्रहणात् क्व शासिदं हलोः इत्यत्र इति पूर्वं प्रतिपादितमासीत् इति स्मरामि कथयति अन्यथा आशास्ते इत्यादावपि इत्त्वापत्तेः अतः आशासः क्वाविति विधिः आशासः क्वौ उपधायाम् इत्त्वं वाच्यम् अतः आङ्गुसर्वपूर्वकात् शासधातुः किप् सर्वलोपः भवति एतेन वार्तिकेन आशासः क्वौ उपधायाम् इत्त्वं भवति आशिस् सकारस्य ऋत्वविसर्गादिकं कृत्वा आशिषः आशीः आशिषौ आशिषः इत्यादीनि रूपाणि अत्र भवन्ति यथा मित्रशीः मित्रशिशौ मित्रशिशः तद्वत् आशीः आशिषौ आशिषः इत्यादीनि रूपाणि अत्र भवन्ति इति शासधातोः क्विबन्तः अयं विशेषः दृष्टः एकत्र मित्र इति उपपदं दृष्टम् अपरत्र आङ् इति उपसर्गरूपम् उपपदम् अस्माभिः दृष्टम् समीचीनं ततः इत्वोत्वे इति मूले उक्तं खलु इत्वोत्वे कस्य विषये इदमुच्यमानमस्ति इति चेत् अग्रे गीः पूः इति उदाहरणद्वयं यद् वर्तते तद्विषये इदमुच्यमानं वर्तते कथयति घृधातोः क्विपि घृ निगरणे इति अस्ति खलु घृ क्विप् ऋत इत्वे केन ऋत इद्धातोः इत्यनेन रपरस्सन् रपरत्वे गिर् क्विप् क्विपः सर्वलोपः सुप्रत्ययः अग्रे कथयति सोर्लोपे गिर् इत्येव अवशिष्यते रोरुपधाया दीर्घः एवं खलु
रोरुपधाया दीर्घ इकः इत्यनेन दीर्घे सति व्याख्याता कथ्यते इति दीर्घे गीर् इति रूपं गीः गिरौ गिरः गिरं गिरौ गिरः इत्यादीनि रूपाणि पूर्वं सुष्ठुश्रुतान्येव साधितानि च इति इत्त्वम् इत्येतस्य अर्थः मूले अग्रे किमुक्तम् उत्त्वम् उत्त्वे इति खलु इत्त्वोत्त्वे इत्यत्र द्वितीयः विषयः कः उत्त्वं तत्र कथयति पृधातोः क्विपि केन क्विपि च इत्यनेन पृक्विप उदोष्ठपूर्वस्य इति ऋतः उत्त्वे रपरत्वे किं जातं पुर क्विप् सर्वलोपः सुप्रत्ययः सुलोपे केन हल्यादिना पुर उपधः दीर्घे केन रोरुपधाया दीर्घ इकः इत्यनेन पूः इति रूपम् इत्यर्थः तर्हि पूः पुरौ पुरः पुरं पुरौ पुरः इत्यादीनि अन्यानि अपि रूपाणि अत्र अस्माभिः द्रष्टव्यानि समीचीनम् इति अयं कश्चन विशेषः अत्र भवति इदानीं तनुच्छत् इति विशेषः प्रयोगः अग्रे साधनीयः वर्तते तदर्थम् अत्र किञ्चन सूत्रं पठ्यते तत् सूत्रं पश्यामः व्याख्याता इङ्गितं करोति इस्मन्त्रन् मूले सूत्रं पश्यामश्चेत् इस्मन्त्रन् क्विषु च इत्यस्ति तत्र षष्ठाध्यायस्य चतुर्थपादस्य 97तमम् इदं सूत्रं भवति इस्मन्त्रन् क्विषु सप्तमी विभक्तेः बहुवचनान्तं भवति अत्र च इति द्वितीयं पदम् अव्ययं भवति व्याख्याता कथयति इस्मन्त्रन् क्वि येषां चतुर्णां द्वन्द्वः नाम इतरेतरयोगद्वन्द्वः भवति इति भावः अष्टाध्याय्यां साक्षात् इतः पूर्वम् अव्यवहितं सूत्रं वर्तते व्याख्याता तत् कथयन् अस्ति छादेर्घेद्युपसर्गस्य कथयति इत्यतः छादेः इति खचिह्रस्वः इतः अपि पूर्वं नाम छादेर्घे इति सूत्रात् पूर्वं सूत्रं भवति ह्लादो निष्ठायां ततः पूर्वं भवति खचिह्रस्वः कथयति इत्यतः ह्रस्वेति चानुवर्तते सम्यक् तदाह येषु छादेरिति येषु केषु इस्मन्त्रन् क्वि एते सर्वे प्रत्ययाः वर्तन्ते येषु प्रत्ययेषु परतः छादिः यः धातुः तस्य छादेः ह्रस्वः भवति अचश्च इति परिभाषा उपतिष्ठते नाम तत्र छादेः कश्चन अच् इति वर्तते तस्य अचः ह्रस्वः अत्र भवति इति भावः समीचीनं कथयति अर्थादाकारस्य गम्यते नाम छादिः यः धातुः तस्य आकारस्य ह्रस्वः भवति इति भावः स्वरान्तरमपि भवति इति तु द्रष्टव्यं कथयति अलोन्त्यपरिभाषाम् आश्रित्य इकारस्य ह्रस्वविधौ प्रयोजनाभावात् छादिः छ आदिः येषाम् इति छादिः इति न अत्र तु सत्यं नैव तथैव अस्ति छकारादिः धातुरेव ग्राह्यः अत्र छदधातोः ण्यन्तम् एतद् नास्ति छकारादिः धातुः ग्राह्यः अस्तु पश्यामः किं वदति व्याख्याता येषु छादे मूले उक्तं खलु येषु छादेः ह्रस्वः स्यात् तनुच्छत् इति साधनीयमस्ति खलु तत्र छदि संवरणे इति धातुः भवति चुरादि स्वार्थनिजन्तः अतः छादि तस्य ह्रस्वः भविष्यति आकारस्य इति भावः अस्तु इदानीम् एषा पङ्क्तिः अवगता भविष्यति पुनः पश्यन्तु अर्थात् आकारस्य गम्यते नाम अण्यन्तः यः छादि इति धातुः तस्य आकारस्य भवति इति भावः अलोन्त्यपरिभाषामाश्रित्य इकारस्य ह्रस्वविधौ प्रयोजनाभावात् नाम णिजरूपः यः इकारः वर्तते सः तु आदौ एव ह्रस्वः अस्ति तस्य ह्रस्वविधानेन किम् एवञ्च ऊदुपधाया गोहः इत्यतः उपधायाः इति नानुवर्तनीयम् अत्रैव नवाशीतितमं सूत्रं भवति ऊदुपधाया गोहः दोषोणौ एवं रीत्या तत्रैव अग्रे इस्मन्त्रन् क्विषु च इति इदं सूत्रं वर्तते अतः उपधायाः इत्यस्य अनुवृत्तेः अपेक्षा नास्ति गौरवं भवति व्यर्थमिति
अग्रे ण्यन्तस्य छादेः दकारोपधत्वात् अस्य दकारोपधत्वं भवति तस्य च ह्रस्वः असम्भवः तत्तु व्यञ्जनम् एवं खलु। अग्रे कथयति इस् छदिः मन् छद्म त्रन् छत्रं क्वौ उदाहरति नाम एकमेकम् उदाहरणं क्रमशः अत्र कथयन् अस्ति। छद धातोः छादि इति ण्यन्तात् धातोः इस् प्रत्यये सति छदिः इति रूपं भवति एतेन ह्रस्वः भवति। णेर्णिट् इत्यनेन इकारस्य लोपः इस् प्रत्ययस्य इ इति अवशिष्यते अयम् इस् धातुः औणादिकः स्यात् अग्रे पठ्येत। छद्म इत्यत्रापि तथैव छादि इति धातोः मन् प्रत्यये सति धातोः ह्रस्वः भवति णेर्णिट् इति इकारस्य लोपः भवति छद्म छद्मन् छद्म इति रूपं सिद्धं भवति नपुंसकलिङ्गे। छदिः इत्यपि नपुंसकलिङ्गे एव छदिः छदींषि छदींषि छदिः छदिषि छदींषि इत्यादीनि रूपाणि स्युः इति चिन्तयामि। त्रनि उदाहृतवान् छत्रं छादयति इति छत्रं छादि इति धातोः त्रन् प्रत्यये सति अयमपि औणादिकः स्याद्वा इति द्रष्टव्यं। त्रन् प्रत्यये सति अकारस्य ह्रस्वे सति छद् त्र दकारस्य चर्त्वेन तकारः छत्र छत्र णेर्णिट् इति तु सर्वत्र द्रष्टव्यं छत्रम् इति रूपं सिद्धं भवति। क्रमशः अत्र उदाहरणानि उक्तवान् व्याख्याता। प्रकृते कथयति व्याख्याता अग्रे कथयति क्वौ नाम मुख्याधारा क्विप् इति प्रत्ययस्य वर्तते खलु अतः क्विप् प्रत्ययस्य उदाहरणम् अग्रे इदानीं प्रस्तुवन् वर्तते। कौ उदाहरति तनुच्छदिति तनुञ्छादयति विग्रहः क्विप् चैतन्येन क्विप् एवं खलु। अतः तनुच्छादि चुरादि णन्तः धातुः तनुच्छादि क्विप् क्विपः स्वरलोपः णेर्णिट् इत्यनेन णेः लोपः इस्मन्त्रन् क्विषु च इत्यनेन आकारस्य ह्रस्वः ततः तनु छत् छे च इत्यनेन तु किसति तनु छत् तनु छद् इति भवति। वावसाने इति विकल्पचर्थद्वारा तनु छत् तनु छद् इति रूपद्वयमत्र लभ्यते। मूले तु एकमेव रूपं दत्तमस्ति तनु छत् इति समीचीनं। ततः अग्रे कः विचारः अस्ति इति पश्यामः। अथ तनेः शमेश्च क्विपि विशेषमाह अनुनासिकस्य क्विज्झलः अनुनासिकस्य क्विज्झलो इति सूत्रं पूर्वं पठितं खलु। मूले उक्तवान् खलु अनुनासिकस्य क्वि इति दीर्घः एवं खलु। मोनो धातोः प्रतान् प्रशान् तन धातुः शमधातुः च भवति। तन धातोः क्विपि सति प्र उपसर्गपूर्वकात् तन धातोः क्विपि सति अनुनासिकस्य कुज्झलोः इत्यनेन दीर्घः भवति। प्रतन् इति जायते तस्य अकारस्य दीर्घे सति प्रतान् इति सिद्ध्यति एवं खलु। प्रसारयति नाम प्रसारणं करोति यः सः प्रतान् विस्तारणं करोति यः तनु विस्तारयति अस्ति खलु। प्रशान् प्रकर्षेण उपशमयति यः सः प्रशान् पूर्वकात् शम धातुः क्विप् भवति। मोनो धातुः इति विशेषः अत्र स्मर्तव्यः तद् मूले कथयन्नेव अस्ति। मोनो धातोः प्रशान् मोनो धातोः इत्येतस्य प्रयोजनं तु आम् कः धातुः तनेः शमेश्च इति कथयन् अस्ति। तनेः इति स्यात् वा अस्तु तन् धातुः स्वीकृतश्चेत् तर्हि तत्र तु मोनो धातोः इत्येतस्य प्रयोजनं नास्ति यतः तत्र तु नकारः आदौ एव वर्तते। तम् धातुः यदि स्वीकृतः स्यात् तदा कदाचित्
वक्तुं शक्यते यत् मोनो धातोः इत्येतस्य प्रशान् इत्यत्रापि प्रवृत्तिः अस्ति इति। तत्र धातुपाठं यदि परिशीलयामः तर्हि तम् इति धातुः अस्ति, काङ्क्षादिषु अर्थेषु अस्ति। तं स्वीकृतश्चेत् तर्हि तु मोनोधातोः अत्रापि प्रवृत्तिमर्हति, तन्नु स्वीकृतश्चेत् तर्हि तत्र तु नकारः आदौ एव अस्ति। सम्यक्। प्रशान् इत्यत्रापि सिद्धिः अस्माभिः दृष्टा इव मोनोधातोः इत्यनेन नत्वम्, अपि च अनुनासिकस्य कुज्झलोकि इत्यनेन दीर्घस्तु न विस्मर्तव्यः। सम्यक्। अग्रे व्याख्याता कथयति अक्षद्यूरित्यत आह छोरिति मूले पश्यन्तु। छो षूडनुनासिके च इति सूत्रं पूर्वं पठितं खलु। सतुक्कस्य छस्य वस्य च क्रमात् छः ऊठ् श छ ऊठ् एतौ आदेशो भवतः अनुनासिके क्वौ झलादौ चक्मीति इति खलु। उदाह्रियते अक्षद्यूः। व्याख्याता अक्षैर्दीव्यति इति विग्रहे दिवधातोः क्विप् चैतन्येन क्विपि वकारस्य तर्हि का स्थितिः जाता। अक्ष दिव क्विप्, क्विपः सर्वलोपः, वकारस्य ऊठिकेन छो-षूडनुनासिके चैतन्येन का स्थितिः जाता। अक्ष दि ऊ इकारस्य यणिति भावः अक्षद्यू विभक्तिकार्ये कृते अक्षद्यूः इति रूपं सिद्धं भवति इति भावः। ऊकारान्तशब्दः। सम्यक्। पूर्वं पठितं ज्वरत्वरेति सूत्रं स्मारयति, तस्य उदाहरणं च प्रस्तौति। ज्वरत्वरस्त्रिव्यव्यमवामुपधायाश्च इति सूत्रं पठितं खलु। तत्र किमुक्तं, ज्वरादीनाम् उपधावकारयोः ऊठ् अनुनासिके क्वौ झलादौ क्ङीति। उपधावकारयोः द्वयोः स्थाने ऊठ् भवति। समीचीनम् इति स्मर्तव्यम्। पूर्वमिदं सूत्रं सुष्ठु पठितमस्ति। व्याख्याता कथयति ज्वरधातोः क्विपि का स्थितिः जाता। ज्वर क्विप् अकारवकारयोः ऊठि जूरिति रूपम्, एवं खलु। कथयति ऊठि वृद्धिः केन, रोरुधाया दीर्घ इकः इत्यनेन खलु। ज्वर इति भवति खलु, ऊठसम्प्रसारणं जातम्। ऊठसम्प्रसारणम् अकारवकारयोः स्थाने जातम्। सम्यक्। अतः जूः इति सिद्धं भवति। जूः जूरौ जूरः इति कथयति। ऊकारः तु दीर्घरूपः आदौ एव तत्र वर्तते। वृद्धिः इति जूः इत्येतस्मिन् विषये नोच्यमानं वर्तते, सः भिन्नः विषयः। पश्यामः। स्त्रिवेः क्विपि, परन्तु ततः पूर्वं तूः इत्यपि खलु एकम् उदाहरणं दृश्यते। त्वरधातोः तदुदाहरणं। त्वरधातोः क्विपि अकाररेफयोः स्थाने ऊठ् भवति। त उ तू विभक्तौ तूः तुरौ तुरः, तूः तूरौ तूरः इत्यादीनि च उदाहरणानि अत्र द्रष्टव्यानि। सम्यक्। अग्रे स्रूः इति दृश्यते। ज्वरत्वर अग्रिमः धातुः कः। ज्वरत्वर स्रिवि, एवं खलु। तद्धातोः स्रूः इति उदाहरणं वर्तते। व्याख्याता कथयति स्रिवेः क्विपि, स्रिव क्विप्, स्रिविति इकारान्तः एव अस्ति। कथयति इकारवकारयोः रूढि का स्थितिः जाता। श्री उ, एवं खलु। धातुः का स्रिवि इति अस्ति खलु। स्रिव, इदित् धातुः। स्रिव अर्थात् वकारान्तः धातुः। अतः
स्रिव इत्यत्र इकारः अपि च वकारः यः वर्तते तयोः ऊट् भवति। का स्थितिः जायते? स्रू विभक्तिकार्ये कृते स्रूरिति रूपं। सम्यक्। स्रूः स्रुरौ स्रुरः एवं रूपाणि स्युः वा इति चिन्तयामि। यतः जूः जुरौ जुरः, तूः तुरौ तुरः, स्रूः स्रुरौ स्रुरः। अग्रे कथयति व्याख्यातः ज्वरत्वरस्रिवि अवि अव धातुः अस्ति अग्रिमः, अवरक्षणार्थकः। व्याख्यातः कथयति अवधातोः क्विपि अवक्विप् अकारवकारयोः रूढि ऊरिति रूपम्। एवं खलु। वृद्धिरिति तत्र वृद्धिः कस्मिन् विषये उच्यमाना वर्तते? प्रायः जनावौ जनावः, जनौः जनावौ जनावः इति एतस्मिन् विषये उच्यमानं वर्तते। अस्तु, ऊः इति रूपं तु साधितम्। ऊः उवौ उवः इत्यादीनि तु अवधातोः रूपाणि स्युः। तत्र निमित्तं किमस्ति? क्वौ परतः अनुनासिके झलादौ क्नीति च इति च उच्यते खलु। अस्तु, अग्रिमं रूपं जनौ जनावौ जनावः इत्यादीनि रूपाणि साधनीयानि वर्तन्ते। व्याख्यातः कथयति जनानवति इति विग्रहः। जनान् अवति इति विग्रहे कथयति अवेः क्विपि, नाम जन इति उपपदे अवधातोः क्विप् प्रत्ययः भवति। जन अव क्विप् एवं खलु। अग्रे कथयति अकारवकारयोः रूढि जन ऊ इति स्थिते आदुगुणः इति गुणं बाधित्वा एते धोत्युड्सुति वृद्धिरौकारादेश इत्यर्थः। क्व मूले यदुक्तं वृद्धिः, ऊठ एतदनन्तरं वृद्धिः इति यदुक्तं तस्य सम्बन्धः जनौ इत्यत्र वर्तते इति भावः। तर्हि जनौ औकारान्तशब्दः भवति। जनौः जनावौ जनावः, सुद्यौः सुद्यावौ सुद्यावः इत्यादीनि रूपाणि यथा शब्दाधिकारसाधितानि तद्वदेव अत्रापि रूपाणि अवगन्तव्यानि इति भावः। समीचीनं। ततः ज्वरत्वरस्रिवि अवि, ज्वरत्वरस्रिवि अव मव धातुः अस्ति खलु अग्रे, तस्य मूः मुवौ मुवः, यतः ऊः उवौ उवः तद्वत् मूः मुवौ मुवः। व्याख्यातः कथयति मवेः क्विप् मव क्विप् अकारवकारयोः रूढ् मू विभक्तिकार्ये मूः मुवौ मुवः इति रूपं सिद्धं भवति। सु उपसर्गः यदि स्वीक्रियते तदा सुमूः सुम्वौ सुम्वः इति भवति। व्याख्यातः कथयति सुम्वौ सुम्व इति अनेकाच्त्वात् गतिपूर्वत्वाच्च यण् इति भावः। एवं खलु। केन? ओः सुपि इत्यनेन इति भावः। समीचीनं। रादिति मूले उक्तं खलु राल्लोपः। व्याख्यातः कथयति मूर्च्छाधातोः क्विपि मूर्च्छा क्विप् राल्लोपः इति छकारस्य लोपे, मूर्च्छा इति आदित् खलु, मूर्च्छ क्विप् इति भवति खलु। छकारस्य लोपे केन? राल्लोपः इत्यनेन किम् अवशिष्यते? मुर् इति। सुलोपे मुर्, रोरुपधाया दीर्घ इकः इत्यनेन दीर्घः सति मूर् इति रूपमिति व्याख्यातः कथयति। प्रथमाविभक्तेः एकवचने मूः, मुरौ मुरः इति कथयति। अपदान्तत्वान् नोपदः दीर्घः, अतः अत्र मुरौ मुरः इति भवति। मूः मुरौ मुरः इति इमानि रूपाणि भवन्ति। एवं खलु। इति इमानि रूपाणि। अग्रे धुर्वी, एवं खलु। इदानीं वयं ज्वरत्वर इति सूत्रात् बहिः आगताः स्मः। धुर्वी धूः कथयति धुर्वी धातोः गत्यर्थकः प्रायः क्विपि, गत्यर्थको वा हिंसार्थको वा इति स्मरामि। क्विपि राल्लोपः,
नाम वकारस्य लोपः भवति इति वकारस्य लोपे सुलोपे र्वोर्वधाय दीर्घैकः इति दीर्घे धूरिति रूपमिति भावः। धूः धुरौ धुरः इति इमानि च रूपाणि अत्र सिद्धानि भवन्ति इति कश्चन विशिष्टानि रूपाणि अपि अत्र उक्तानि। समीचीनम्। इदानीं षष्ठं सूत्रम् अग्रे पुनः पठ्यमानं वर्तते एकं। तत्र मम पुस्तके सूत्रसङ्ख्यायां दोषः जातः वर्तते। तृतीयाध्यायस्य सूत्रमिदं दर्श्यमानं वर्तते, तथा नास्ति। इदं सूत्रं षष्ठाध्यायस्य वर्तते। व्याख्यायां मूले च दृश्यते यत् सूत्रं गमः क्वौ षष्ठाध्यायस्य चतुर्थपादस्य 40 इदं सूत्रं भवति। अत्र गमः इति पञ्चम्यन्तं पदं भवति। पञ्चमी विभक्तेः एकवचनान्तं पदं भवति। क्वौ इति तु सप्तम्यन्तं, सप्तमी विभक्तेः एकवचनान्तं रूपं भवति। मूलतः शब्दस्तु अत्र क्वि इति भवति, तस्य सप्तम्यन्तं क्वौ इति। आम्, व्याख्याता कथयति अनुनासिकलोपः स्यात्। अग्रे कथयति शेषपूर्णमिदं। मूले उक्तं खलु अनुनासिकलोपः नाम गमः, गम् धातोः अनुनासिकस्य क्वौ परतः लोपः भवति इति भावः। व्याख्याता कथयति अनुदात्तोपदेशवनति तनोत्यादीनाम् अनुनासिकलोपो झलिक्ङिति इति सूत्रात् व्याख्याता कथयति इत्यतस्तदनुवृत्तेरिति भावः। झलादिप्रत्ययपरकत्वाभावात् अनुदात्तोपदेशेत्यप्राप्तौ वचनम्। अनुदात्तोपदेशवनति इत्यनेन निमित्ताभावे नाम क्वौ परतः मलोपः न प्राप्यमाणः आसीत् इति कृत्वा इदं वचनं नाम गमः क्वौ इति वचनं कृतमिति भावः। एवं खलु रूपं साध्यते अङ्गगत्। अङ्गाख्यं देशं गच्छति, अङ्गं गच्छति इति विग्रहः वस्तुतः, परन्तु अङ्गाख्यं देशं गच्छति इति अङ्गगत् इत्युच्यते। एवं खलु। तर्हि कथयति क्विपि मकारलोपे तुक्। क्विपि मकारलोपः भवति अङ्ग उपपदे गमधातोः क्विपि मकारलोपे। केन मकारलोपः गमः क्वौ इत्यनेन, अतः अङ्ग ग इत्येव अवशिष्यते। क्विपः तु सर्वलोपः भवति। तुक् व्याख्याता कथयति मकारलोपे तुक् ह्रस्वस्य पिति कृति तुक् इत्यनेन। अतः अङ्गगत्, अङ्गं गच्छति इति अङ्गगत् इति रूपं भवति। ततः एवं वङ्गगत्, कलिङ्गगत् इत्यादीनि रूपाणि अपि साधनीयानि। वर्तमाने अन्यानि अपि उदाहरणानि वक्तुं शक्नुमः। कर्णाटकगत्, केरळगत्, हिमाचलगत् एवं वक्तुं शक्यते। सम्यक्। वार्तिकमत्र पठ्यते। व्याख्याता कथयति गमादीनामिति मूले गमादीनामिति वक्तव्यं। नाम गमः क्वौ केवलस्य गम इत्येतस्य मकारलोपः अथवा अनुनासिकलोपः न, अत्र अन्येपि केचन धातवः सन्ति, तेपि अत्र द्रष्टव्याः। एवं खलु। तर्हि किं साधनीयम् इति चेत् पुरी तत् इति कथयति व्याख्याता पुरिः हृदयाख्यः मांसखण्डविशेषः। पुरिः इकारान्तशब्दः तन्तनोति अर्थात् आच्छादयति इति विग्रहः। पुरी पुरी तत्, परन्तु पुरी इति ह्रस्वः यदि स्वीक्रियते तर्हि
तत्र दीर्घः कथं स्यात्? वा न वा? वदिष्यते, वक्ष्यते, दीर्घोऽपि वक्ष्यते अग्रे। तत्र सूत्रमेकं वक्ष्यते। अस्तु, तत्सूत्रमस्माभिः पठितं वर्तते इति स्मरामि। तत्र पुरि उपपदे तन्नधातोः क्विपि, क्विप् चैतन्येन क्विपि, ततश्च गमादीनां चेति वक्तव्यं। गमादीनाम् इति वक्तव्यम् इत्यनेन वार्तिकेन अनुनासिकलोपः पुरि त, क्विपः सर्वलोपः, तुगागमः पुरि तत्। व्याख्याता कथयति हृदयकमलाच्छादको मेदो विशेषः। अस्तु, पुरी तथा हि हृदयमाच्छाद्यते इति श्रुतिरिति कर्किभाष्यं। तनेः क्विपि नकारलोपे तुक्। अस्तु, न हि वृत्तिवृषि समासप्रपञ्चने क्वचिदिदं सूत्रं पठितम् इति स्मरामि। तत्र उपानत्, निवृत्, प्रावृत् इत्यादीनि रूपाणि अस्माभिः दृष्टानि आसन्। सूत्रं किं? न हि वृत्तिवृषिव्यधिरुचिसहितनिषुक्वौ इति षष्ठं सूत्रं कथयति। इति पूर्वपदस्य दीर्घः, अतः पुरीतत् इति सिद्धं भवति। संयत् इति मूले कथयति यमेः क्विप् मलोपे तुक् गमादीनाम् इति वक्तव्यम् इत्यनेन मलोपः तुक् सति संयत् इति रूपं सिद्धं भवति। सुनत्, नमेः क्विपि मलोपे तुक् शोभनरीत्या नमति यः सः सुनत्, शोभनरीत्या यच्छति यः सः संयत्, न सम्यक्तया यच्छति सः संयत्, एवम् अर्थः अपि अत्र द्रष्टव्यः। समीचीनम्। अग्रे पुनः अत्र वार्तिकमस्ति। व्याख्याता कथयति ऊचेति। मूले पश्यामश्चेत् ऊचगमादीनामिति वक्तव्यं लोपश्च इति वार्तिकं वर्तते। ऊति लुप्तप्रथमाकं च इति अव्ययं गमादीनां षष्ठ्यन्तं गम आदौ येषान्ते गमादयः तेषां गमादीनाम् इति अव्ययं वक्तव्यमिति प्रथमान्तं, लोपः इति प्रथमान्तं, च इति पुनः अव्ययम्। तत्र व्याख्याता कथयति गमादीनाम् उपधायाः ऊभावश्च इति वक्तव्यम् इत्यर्थः। ऊचगमादीनां वक्तव्यं लोपश्च। व्याख्याता कथयति लोपश्च इति चकारात् अनुनासिकलोपः समुच्चीयते इति भावः। उदाह्रियते। अग्रे गूरिति मूले अस्ति खलु, अग्रे गूः, अग्रे भ्रूः। व्याख्याता कथयति अग्रे गच्छति इति विग्रहः भवति अत्र इति भावः। गमेर्मकारस्य ऊभावः, वस्तु विग्रहे इति वक्तव्यम्, इति विग्रहे। एवं खलु। तर्हि का स्थितिः जायते? अग्र गम क्विप्, क्विप् चैतन्येन क्विप्। सत्यं, क्विप् तु भवेदेव खलु। गमेः अकारस्य ऊभावः। का स्थितिः? अग्रे गम, क्विपः सर्वलोपः, अग्रे गम, इदानीम् ऊकारः जातः, अग्रे गूम् इति जातं। मलोपश्च अग्रे गू इति, तत्पुरुषे कृते बहुलमित्यलुक्, नाम अग्रे इति सप्तम्याः अलुक् भवति इति भावः। अग्रे गूः इति रूपं सिद्धं भवति। अर्थः अग्रे गच्छति इत्येव, अग्रे गूः। सम्यक्। अग्रे कथयति भ्रमेरकारस्य ऊभावः मलोपश्च। क्व?
अग्रे भ्रूः इत्यत्र एवम् एवम् अग्रे भ्रमति इति विग्रहः द्रष्टव्यः। अग्रे भ्राम्यति अग्रे भ्रमति इति अपि भवितुमर्हति। अग्रे भ्रमति इति विग्रहे अग्र इति उपपदे सप्तम्यन्ते उपपदे सति भ्रमधातोः मकारस्य ऊभावः अग्रे भ्रू मलोपश्च अनेन वार्तिकेन केन ऊचगमादीनामिति वक्तव्यं लोपश्च अग्रे भ्रू विभक्तिकार्ये अग्रे भ्रूः इति इदं पदं सिद्धं भवति। अग्रे भ्रूः अग्रे भ्रुवौ अग्रे भ्रुवः अग्रे गुगुः अग्रे गुवौ अग्रे गुवः इत्यादीनि रूपाणि स्युः इति चिन्तयामि। अग्रे अस्मिन् वार्तिके एतावानेव विशेषः। सूत्रं पठनीयं वर्तते। मूले व्याख्यायाञ्च सूत्रं दृश्यते। स्थः कचा इत्यस्ति। तत्र स्थः इति पञ्चमी विभक्तेः एकवचनान्तं रूपं भवति स्था इत्येतस्य। क इति प्रथमान्तं लुप्तप्रथमाकं पदं भवति। च इति अव्ययपदं भवति। व्याख्याता स्थ इति पञ्चम्यन्तं चात् क्विबिति सूत्रार्थं कथयति। उपसर्गे अनुपसर्गे च सुबन्ते नाम प्रकृते सत्सु द्विषद्रुह इत्यतः अनुपसर्गेऽपि इति अनुवर्तते। क्विप् च इत्यतः क्विप् सुपि स्थः इत्यतः सुपि इति धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। अतः उच्यते उपसर्गे अनुपसर्गे च सुबन्ते उपपदे धातोः कप्रत्ययः स्यात्। एवं खलु वा न वा? क्विप् चेति फलितं क्विबपि भवति कप्रत्ययोऽपि भवति क्विबपि भवति इति भावः। तत्र उदाह्रियते संस्थः व्याख्याता कथयति शमित्यव्ययं सुखे तत्पूर्वकात् स्था धातोः कप्रत्यये आतो धातोः संस्थ अ मकारस्य अनुस्वारः भवति। विभक्तिकार्ये कृते संस्थः संस्थौ संस्थाः इत्यादीनि रूपाणि भवन्ति। अग्रे कथयति संस्थाः कथयति क्विपि रूपं वा न वा? उभयोः अर्थः कः? सुखं स्थापयति इत्यर्थः। तिष्ठतिरन्तर्भावितण्यर्थः प्रकृते अन्तर्भावितण्यर्थः भवति स्था धातुः। संस्थाः इति भाष्यप्रयोगात् पृषोदरादित्वात् घुमास्था इति ईत्वन्न अनन्तरं संस्थीः इति किमपि अनिष्टं भवति स्म इति भावः। एवं खलु? अग्रे कथयति केचित्तु कचेति चकारात् अनुकृष्यते इत्याहुः। परन्तु भाष्ये तथा नास्ति। अन्यथा भाष्ये प्रामाण्यम् अपि यत्र चर्च्यते स्म। समीचीनम्। अग्रे कश्चन विचारः इतोपि अत्र अस्ति। किं कथयति ननु सुपिस्थः इति कप्रत्यये क्विप् च इति क्विपि च सिद्धे किमर्थम् इदमित्यतः आहा एवं खलु? सुपिस्थः इति पूर्वं पठितमेव वर्तते। क्विप् च इति चापि पठितं प्रत्ययद्वयमपि सिद्धं तर्हि इदं कुतः इत्यतः आह किमाह शमिधातो रित्यचमिति मूले शमिधातोः इत्यचं बाधितुं सूत्रम्। अन्यथा धातुग्रहणसामर्थ्यात् क्रियों हेत्वादिषु टप्रत्ययमिव शम्पूर्वात् स्था धातोः कं क्विपं च अच् प्रत्ययो बाधेत इति भावः। अच् प्रत्ययस्य बाधः स्यात्। तथा चेत् अपेक्षितानि इष्टानि रूपाणि न लभ्येरम् इति भावः। इति एतावान् विशेषः स्थः कच इति सूत्रगतः भवति।
अग्रे मूले व्याख्यायाञ्च सूत्रं दृश्यते सुप्यजातौ णिनिस्ताच्छील्ये इति। तत्र सुपि इति सप्तम्यन्तं पदं भवति। सप्तमी विभक्तेः एकवचनान्तम्। अजातौ इदमपि सप्तम्येकवचनान्तम्। णिनिः इति तु प्रथमान्तम्। प्रथमा विभक्तेः एकवचनान्तं भवति णिनिः। ताच्छील्ये इति च सप्तम्यन्तं सप्तमी विभक्तेः एकवचनान्तं भवति। प्रकृते धातोः प्रत्ययः परश्च इति अनुवर्तते। व्याख्याता कथयति सुपिस्थः इत्यतः सुपीत्यनुवृत्तौ पुनः सुग्रहणम् उपसर्गेऽपि विधानार्थम्। सुबन्ते सामान्य सुबन्ते उपपदे सत्यपि भवति, उपसर्गरूपे उपपदे सत्यपि भवति इति भावः। अयं णिनिः इति भावः। अन्यथा आतोऽनुपसर्गे इत्यतः अनुपसर्गे इत्यनुवर्तेत तद्धनयन्नुदाहरति उष्णभोजीति। अस्तु, उदाहरणं तु पश्यामः। आदौ सूत्रार्थं पश्यामः। मूले सूत्रार्थः दत्तः अस्ति खलु। विग्रहोऽपि अस्ति अजातौ, न जातिः अजातिः, तस्याम् अजातौ खलु। ताच्छील्ये तत्र तद्धितशक्तिः वर्तते। सः तद् शीलं यस्य, सः तच्छीलः, तस्य भावः ताच्छील्यं शयन्तम् इदं भवति। उदाह्रियते न सूत्रार्थः कः दृष्टः। अजात्यर्थे सुपि उपपदे सति नाम जातिभिन्नं सुबन्तम् उपपदं स्यात्। धातोः णिनिः स्यात् ताच्छील्ये द्योत्ये। धातोः णिनि प्रत्ययः भवति ताच्छील्यार्थे गम्यमाने अथवा ताच्छील्यार्थे द्योत्ये इति सूत्रस्य अर्थो भवति। कर्तुः शीलम् अर्थात् स्वभावः अत्र तच्छीलशब्दात् ग्राह्यः, ताच्छील्यशब्दात् ग्राह्यः इत्यपि न विस्मर्तव्यम्। एवं खलु। उदाह्रीयते उष्णभोजीति व्याख्याता कथयति उष्णभोजनशील इत्यर्थः। तर्हि प्रकृते विग्रहः कथं कर्तव्यः। उष्णं भुङ्क्ते तच्छीलं नाम अथवा उष्णं भोक्तुं शीलं यस्य वर्तते, उष्णं भुङ्क्ते, विग्रहस्तु उष्णं भुङ्क्ते इत्येव। ताच्छील्यार्थः अत्र नाम तस्य स्वभावः एव तादृशः वर्तते। कः नाम उष्णम् उष्णं भुङ्क्ते सः इति भावः। तर्हि उष्ण इति उपपदे भुज धातोः णिनि प्रत्ययः, णिनेः इन् अवशिष्यते। ह्रस्व नाम अत्र ह्रस्वस्य उपधागुणः पुगन्तलघुपदस्य च इत्यनेन लघुपदस्य गुणः भवति। उष्णभोज इन् उष्णभोजिन् सौ च इत्यनेन दीर्घेन लोपे उष्णभोजी इति प्रथमाविभक्तेः एकवचने रूपं भवति सिद्धम्। द्विवचने बहुवचने तु उष्णभोजिनौ उष्णभोजिनः इत्यादीनि अन्यानि अपि रूपाणि अत्र द्रष्टव्यानि। ततः शीतभोजी शीतं भुङ्क्ते इति ताच्छील्यं गम्यमानम् अस्ति यदि, तर्हि शीतभोजी इति अत्र सिद्धं भवति। ततः अजादौ किं ब्राह्मणान् आमन्त्रयिता। अजादौ इति क्षन्तव्यम्, अजादौ इति न अजातौ इति किम्। ब्राह्मणान् आमन्त्रयिता। अत्र ब्राह्मण इति शब्दः जातिवाचकः वर्तते, उपपदभूतः।
उपपदं यत् सुबन्तं तद् जातित्वं भजते, अथवा उपपदं यत् सुबन्तं तस्य मूलशब्दः यः तद् जातिवाचकशब्दः इति कृत्वैव प्रकृते ब्राह्मण इति उपपदे सति आमुपसर्गपूर्वकात् मन्त्रधातोः णिनि प्रत्ययः न भवति, अपि तु ब्राह्मणान् आमन्त्रयिता इति वाक्यमेव तिष्ठति। आमन्त्र इति एतस्मात् त्रिजन्तः अयं प्रयोगः आमन्त्रयिता इति अत्र सिद्धो भवति इति भावः, णिनिः न भवति इति एकं दलकृत्यं प्रस्तुतम्। अपरं दलकृत्यं मूले उच्यते ताच्छील्ये किम् उष्णं भुङ्क्ते कदाचित्। कदाचिदेव भुङ्क्ते, नाम तस्य स्वभावः नास्ति, उष्णम् एव भोक्तव्यं सर्वदा इति एतादृशस्वभावः, एतादृशं शीलं तस्य नास्ति। अतः ताच्छील्यार्थः नास्ति इति कृत्वा उष्णं भुङ्क्ते इति वाक्यमेव भवति। एवं खलु। अग्रे व्याख्याता कथयति इह उपसर्गभिन्न एव मूले द्रष्टव्यम्। पङ्क्तिः अस्ति मूले, इह वृत्तिकारेण उपसर्गभिन्न एव सुपि उपसर्गभिन्ने एव सुपि णिनिः इति व्याख्याय उत्प्रतिभ्याम् आङि सर्तेरुपसङ्ख्यानमिति पठितम्। व्याख्याता कथयति उपसर्गभिन्न एव इति कथयति अनुपसर्गे इत्यनुवर्तते। सुबग्रहणं तु सत्सूदुष इति सूत्रात् उपसर्गेऽपि इति अनुवृत्तिनिवृत्तये इति भावः इति वृत्तिकारस्य भावः। अस्तु, किम् उपसर्गभिन्ने एव सुपि अणिरिति व्याख्यायनमेवं व्याख्यानं कृत्वा उत्प्रतिभ्यामिति मूले उत्प्रतिभ्यामाङि सर्तेरुपसङ्ख्यानम् इति पठितं। केन? वृत्तिकारेण, नाम काशिकाकारेण। एवं खलु। नाम वार्तिकं तैः पठितम्। उत्प्रतिभ्याम् आङि उत्प्रतिभ्याम् आङि सर्ते, नाम उत् प्रति एतस्मात् परतः आङ् इति भवति, तदा सृधातोः णिनेः उपसङ्ख्यानं कर्तव्यम् इति ते कथयन्ति। व्याख्याता तत् कथयन्नस्ति वार्तिकस्य अर्थः, नाम काशिकावार्तिकस्य अर्थं कथयति। उत्प्रतिभ्यां परे आङि प्रयुज्यमाने सति तत्पूर्वात् सर्तेः णिनेः उपसङ्ख्यानम् इति तदर्थः। उदासारिणी प्रत्यासारिणी इत्युदाहरणं भाष्यविरोधादिति मूले इतोपि द्रष्टव्यं। किम्? हरदत्तमाधवादिभिश्च तदेव अनुसृतम्, एतच्च भाष्यविरोधात् उपेक्ष्यम्। नाम भाष्ये एतादृशं किमपि नास्ति, अतः इदम् उपेक्ष्यम्। व्याख्याता कथयति सुब्ग्रहणम् उपसर्गग्रहणानुवृत्तिनिवृत्त्यर्थम् उपसर्गे अनुपसर्गे सुबन्ते उपपदे धातोः णिनिः इत्येव भाष्ये उदाहृतत्वादिति भावः। तथा च उत्प्रतिभ्यामाङ् सर्तेः इति वचनं नादर्तव्यं। भाष्ये तु भाष्ये तत्पाठस्तु प्रक्षिप्त एविति भावः। भाष्ये तादृशः पाठः प्रक्षिप्तः, तर्हि प्रक्षेपः भाष्येपि अस्ति इति सिद्धं भवति अत्र। अस्तु, अतएव अनुगादिनः इति सूत्र, नाम अनुगादिनष्ठक् इति सूत्रं पूर्वं पठितं खलु, इति सूत्रप्रयोगश्च सङ्गच्छते इति ज्ञेयं। तर्हि अनुगादिनः इत्यत्र अनु इति अस्ति खलु, वा न वा? अनुगादी इति भवति तत्र प्रयोगः। तर्हि तत् कथं सिद्ध्येत? एवं खलु। तत्र भाष्यस्थः अयं प्रयोगः वर्तते। कथयति उपसर्गभिन्ने एव सुपि णिनिः इति मतं शिष्टप्रयोगविरुद्धञ्च इत्याह प्रसिद्धश्चोपसर्गे। अस्तु, इतः आरभ्य कुतः? व्याख्याया पङ्क्ति उपसर्गभिन्न एव सुपि, इतः आरभ्य वयम् अग्रे पठिष्यामः। मूले च प्रसिद्धश्चोपसर्गेऽपि इत्यतः च आरभ्य वयम् अग्रे पठिष्यामः, अग्रिमपाठे पठिष्यामः।
अद्यतनपाठस्तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हृदिमं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च पूर्वकृदन्तप्रकरणस्यास्य 16 एष पाठः अस्माकं क्रमे सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।